वर्तयेत प्रचारयेत त्वां वा संबंधिनेव उपस्थितत्वान् विभक्ति व्यत्यासे न अध्याहार दोष त्वं पादं धर्मो जिगृक्षति सत्य हेतु अंतकरणं वा ननु अधर्म जिगृक्षति कले को अपराध तत्र अधर्म अयम कले इति अपरिच्छिन्न न कालः तस्य कृतादि पद प्रयोगात् अवच्छेदेन वक्तव्य तत्र स्वस्य स्वावच्छेदक भावान् अन्यस्य अभावान् धर्म अधर्म अवच्छेदकत्वेन कृतादि पद प्रयोग तथा केवलं धर्मावच्छेदकं कृतं केवलं धर्मावच्छेदक कली भागस्य उभयावच्छेदकं त्रिता समस्य उभयाच्छेदकं द्वापरमिति कालस्य द्वितीय राशि परिच्छेदार्थम आगमनेन धर्मांशम अपि अतिक्रम्य आगमनादपि धर्मांचा प्रवेश एवं चत्वार स्तोमा कृतं ततः अर्थ ये पंचकलिश इति श्रुतो स्तोमं चतुष्टयात्मकस्य ज्योतिष्ठमादे कृतत्वं निरूपणार्थं धर्मावच्छेदकत्वं कृतस्य अतः तद अतिरिक्तो यह काल पंचात्मकस्य कलिः एतद्भाव चतुष्ट रूपत्वमपि रिक्तस्य अतः पंचत्वं समानस्य अहवा पंच पुण्यानि नक्षत्राणि अतः प्रसंगात् निर्धारितम् अतो यथा आकाशस्य परिच्छेदतो घटादि तस्य घट आकाशस्य प्रदर्शने घट एव प्रदर्श्यते मध्यभागेन तथा अयं कलिरित्यर्थः पूर्वं कृतेन सह समता हीनता च स्थिता अधुना उत्कृष्टता पादत्रय प्रवेशात् तथापि सूत्राम अनुत निषिद्ध पुष्टः स्वशत्रुं धर्मपादं जिगृक्षति शत्रु शेषाच्च अरक्षणीयत्वान् अतएव वेदे उभयोरेव नाम त्रेता कृतशेष द्वापरं कलिशेष एवं धर्मस्य स्वरूपम् उक्त्वा भूमिं स्वरूपं ज्ञानं च आविष्करोति इयम् इच्छा इति चकारात् अतिरिक्त कलिः तस्य विशेषत्व अनिरूपणं चकारेण ज्ञातितम् अस्य घूर्णतयं दोषतयं च इयमी षड्वंशा पूर्वं भगवता न्यासित उतारित उरोः अतिको भारो यस्य भगवत् कुतो अवकारकत्वं गुणः तथा सति भगवत् एकनिष्ठता भगवतेव स्वांश अलंकृता च तदा सीमद्भि इति न्यास स्थापनं सर्वत्र कृतं कौतुकम् अस्याम् अनेन शृंगार रसत्वस्य सूचितम् दोषाणाः शौचतीति भगवत् परित्यागेन शोको दुर्भगात्व ब्रह्मण्य भोगेन पूर्वावस्थां त्यागस्य अश्रुनि कलयति अश्रु कला सकृत दोषाभावार्थमः साध्वीति भाग्यभाव एव त्यागे हेतुः तदा दुर्भगेति अधुनेति त्याग नैकट्यं सूचितम् ननु राग्नां भगवद्रूपत्वात् तद्भोगे को दोषेति तत्र अब्रह्मण्यायति भगवद्धर्म वैपरीत्यं च ब्रह्मण्यपदेन सूचितं नृपत्वाच्च भाक्तं योगाभावान् क्षुद्रा इति च भगवद्विरोधित्वम् आसूर्य क्षुद्र इति श्रुते ते भोक्ष्यन्ति इति शोको रोदनश्च अनेन स्वस्य रस आविर्भाव भावानां न तेषां भोग शेष इति भाव सूचित श्लोक 36 संपूर्ण उपसंहरति इति चकार उक्त समुच्चयार्थ एकवारः कलि निषेधार्थ महारथ इति निग्रह सामर्थ्यम कले देवतात्व तीक्ष्ण खंगेन शिरछेदनम अयुक्तम इति आशंक्यमः अधर्म हेतव इति अधर्म कारणाय निवृत्त्यार्थे चतुर्थी मशक्येभ्यो धूमयितिव अदृश्यतया गमने न प्रयोजनम न वा निस्तार धर्मवाक्यानां श्रवणात् तद अर्थ पर्यालोचनया राज्याने अभिमानादि सकुटुम्बम अस्ति इति ज्ञात्वा स्वनाश भयं परित्यज्य तत्शरणं गत इत्याह तम जिज्ञासुमेति राजचिह्नं छत्रादि लोके आज्ञापनं त्यक्तमेति अर्थः पादमूलमिति स्वस्य पादशेषत्वं ज्ञापितं शरणागत तव सेवकीति भय विवरहिति धर्म चेत प्रेरयेत् तदा मारिष्यति इति भयं कापट्यं वा ज्ञास्यति चरणपादव्याजेन राजानमपि स्पृशति येन तस्यापि अग्रे दुर्बुद्धिर् उत्पश्यति धर्म सानिध्यादि मम अर्थं ज्ञास्यति इति भयं चरणपातान्तरं यज्जातं तदा पतितमिति पादयोरिति गति नाश सूचितं
सोऽपि धर्म बुद्धि उपकाराय भविष्यति। येव भगवत् सायुज्य वीरिति स्वधर्मानुसंधानम न प्रकृति विचारः। धर्म सानिध्याद दयादि प्रवेशि अधर्म सानिध्याद तत्वजात तदा कुपेति। यम दया लौकिकी दीन वत्सलाय वत्सम लातेति पशु दीन विषय न विचार करते। पूर्वज कीर्ति रक्षार्थ न अस्य बुद्धि जाता स्वधर्म वे जाते शरणामिति उक्तम्। लोकोपवाद भयादपि तदा श्लोक्य इति इदं वक्ष्यमाणमः च अनिष्टं निवर्तितम् इष्टं च प्रयच्छति इत्यर्थः। असंयोति मुख प्रसादो गर्वलेश संबंधोवान् कलेः कंपं दृष्ट्वा कालांतरे मारिष्यति इति शंका अस्य वर्तत इति अनुमाय तन्निवृत्त्यर्थमः न ते गुडाकेशेति। गुडाका निंद्राय तस्य ईशो अर्जुन अनेन माया मोह भावान् न त्वत्कृतम् अस्माकं भयमिति सूचितम्। यशोधराणामिति च यशो लज्जया अपि अधर्मं न करिष्यामीति भाव। सत्य प्रतिज्ञार्थं वा अहं तु पौत्र एव अन्ये अपि ये केचन अर्जुनस्य यशोधारका ते अपि अन्य अग्रे बद्ध्वाञ्जले तव किमपि भयं नास्ति। इंद्रादिरपि भयजननात् असमर्थमित्यर्थः। परम अस्मदीया आज्ञा परिपालयित्याह न वर्तितव्यमिति। कथंचन केनापि अंशेनेति स्वस्य जम्बूद्वीपादि राज्यम् अल्पमेव निरूपयति क्षेत्रमिति उत्पत्ति स्थानं वा अथवा यदेव द्विजं प्रतिशति तदेव उत्पश्यतीति त्वया न स्थातव्यं ततहेतु अधर्म बन्धुरिति। अधर्म निवारणे दण्डेन वा अपकारं करिष्यति सूचितम्। अतः एव इदानीं पाषण्डिनं निराकरणेन निराकर्तुं भयम्। ननु राज्ञा एतदेव कार्यं तद् प्रजा शिक्षिणं दण्डस्य अतो लाभ हेतु मां कुतो निवारयिष्यति इति तत्राह त्वां वर्तमानमिति। यदि राजानं तैवा स्युः तदा तेषां लाभो भवेत्। तेषामपि अधर्मत्वेन स्वरूपनाशात् किं लाभेन स्वस्यापि तथात्वेन अनुमोदनाच्च लाभस्य। अतएव नरदेवदेहेषु वर्तमानं त्वाम् अधर्म समो अपि प्रविष्ट स च प्रत्यक्षो अस्मास्वपि वर्तत इति दाम निर्दिशति। तम अधर्म पुंगम एव गणयति। नव तस्य प्राण लोभः परद्रव्याभिलाष ततः तत्सिद्ध्यर्थम् अनुतम मिथ्येव त्वयेवं कृतमिति वाच्यतापनादि पतियोगिनो बलवत्ते चौर्यं गुप्ततया वित्तहरणम्। दौर्बल्ये तु अनार्यं प्रत्यक्षत एव श्रीरत्नादिहरणम्। आर्य विरुद्धशीलत्वाच्च तस्य अनार्यत्वं तस्मात् असक्तो अहम् अपराधकरणम् अग्निदहादि ततो ज्येष्ठा दारिद्र्य संपादनम् चकरा स्वस्यापि दारिद्र्यम् ततो वचन चातुर्यमाया ततः कलह पुनर्विश्वासनं दम्भश्च चकरात् कलहान्तरं मारणं वा उपसंहरयति न वर्तितव्यमिति। हे अधर्म बंधो तस्मात् हेतु न वर्तितव्यम् अधिकरणस्य तद्विरोधित्वं प्रकटयति धर्मणेति। धर्मेण कायिकेन सत्येन वाचिकेन चकरात् मानसिकेन काय वांग मनो भी ये धर्म कर्तारः तेषामेव स्थान योग्य तथापि देश विशेषं निर्देशति ब्रह्मावर्तीति। यदि धर्म क्षेत्रं तथा यदि निर्दिष्टो धर्मः उत्पन्नो तथा अन्यत्रापि अधर्ममपि नास्ति। अतो धर्म क्षेत्रे त्वया न स्थातव्यं न च कदाचिदपि तत्र धर्म शून्यता। देवानामपि देवयजनत्वेन निरन्तरं यज्ञ संभवान् तथा यत्र यजन्ति अग्निरिति तत्रापि मुख्य धर्म प्रकारेण यजन्त्यः यज्ञेश्वरमिति। यज्ञेन यज्ञम् यजन्तं देवायति श्रुति अनुसन्धेय। ननु अहमपि एकदेशे स्थास्यामि इति चेत् तत्राह यज्ञवितान विज्ञानिति। यज्ञवितानो यज्ञविस्तान उक्त्यादयः तत् विशेषज्ञ अनेन त्वयि प्रविष्टे ते तदानीमेव ज्ञास्यन्ति ततो न करिष्यन्ति इति सूचितम्। ननु किं यज्ञः यही का इष्ट सिद्धि त्वयैव कर्तव्य परलोकस्तु विचार्य तत्राह अस्मिन्निति। अस्मिन् देवजने हरि ईज्यमान उद्देश्यो यज्ञ पुरुषो विष्णुरेव स
साक्षात् भगवान्। ननु देवा एवेन्द्रिय भावादय तत्रापि युज्यन्ते तत्र युज्या आत्ममूर्तिरिति च युज्यानाम् आत्ममूर्ति च अयम् ततः किमतः भजतां समतनोति इति। भक्ति मार्गानुसार्य आदिदैविक यज्ञ इति तथा न दष्ट द्वारा फलम किंतु कृत्वा देवता फलम प्रयच्छति इति। स्वस्य उद्देश्य भावाद्वाचे भगवतस्य तथात्मान अतः प्रीतिरेव द्वारम आध्यात्मिकेषु च अदष्ट द्वारा फलम भौतिकेषु भूत संस्कार द्वारा सर्वत्र च भगवान फलदाता फलम मत उपपत्तिरिति तदा भजतां समतनोति इति। धर्म पक्षे निस्तार भाव अमोघा च न कामः स्थिर जंगमानं च न फल संबंध अतो यथा वेदम यज्ञ करण मात्रैव फलम च किंच अग्नि संतुष्टो भगवान ज्ञानम अपि प्रयच्छति अंतर्बहिश्च प्रकृतो भवति इत्या अंतर्बहिरिति च एकस्य उभयत्र स दृष्टान्तमः वायुम्रेवेति। प्राणवायु शब्द भेदे अपि यथा पदार्थस्य एकत्वं तथा भगवान अंतर्बहि पदार्थत्वेन च व्यवह्रियमाणो अपि एक एव इति अर्थः। ननु दृष्टान्तमेव भगवान तथा अस्तु सर्वत्वाच्च अतः एष आत्मेति न प्राणमात्रं स्वस्य किंतु अयम् आत्मा एष इति भक्त्या स्फुरन्तं भगवन्तं निर्दिश्यते। एवं प्राप्त जीवा उभयो विशेषं पार्थयितुं पुनः नम्र भावनायां कृत्वा वंचयितुम् आरम्भत इत्याह परीक्षित एवमिति। आदिष्ट आज्ञप्त जात वेपतुः प्रतिज्ञां सत्यां करिष्यति इति इदानीं गन्तव्यं पतिते च विलम्बं तुष्टिन् भावो वा अशक्य इत्या उद्यताम् अस्ति। कृतपूर्वापराधस्य आवश्यक दंड कर्तृत्वं ज्ञापयति दंड पाणिमिवेति सकृत अपराध सोढः अतः परम मारयिष्यति इत्याह उद्यन्तमिति विज्ञापनमः पत्रेति। हे सर्वभौमः हे सर्वभूमितैव अहमपि तदीय अतो मद अधिष्ठित भूमिरेव त्वम् ईश्वर इति ज्ञापितु। परम अस्माकं स्वातन्त्र्यं शीतम् अधुना तव आज्ञया कर्तव्या इत्यः अथेति भिन्न प्रक्रमेण तदाज्ञा यत्र क च वक्ष्यामि मम स्थितो नास्ति संदेहः परम त्वया रोषो न विधातव्य जीवता च कच्चित् स्थातव्यं जीवनं च त्वयैव दत्तम् अतः स्पष्टतया तद् आज्ञा व्यतिरेके अपि जीवन रक्षणार्थम् अत्येव आज्ञा मत् कार्यदर्शनाच्च क्रोधं करिष्यति तत्राह लक्षय अतएव सास्यामि तत्तेव त्वम् आत्सरासनं द्रक्ष्यामि अतो यत्र स्थित्वा त्वम् आत्सरासनं न द्रक्ष्यामि तत्स्थानं देहि इत्या तन्मय इति चातुर्येण पाठितं त्वं द्रक्ष्यामि सरासन रहितम् अतो मद्दर्शनमात्रमेव सरासनं त्यक्तव्यमिति भावः। धर्मभूतां श्रेष्ठेति याचित दानं दत्त परिज्ञानं च सूचितम् यद्यपि अहं ततस्थास्यामि परं त्वया निर्दिष्टव्यं तद् आज्ञया चेत् स्थिति नियमनेन स्थितिः स्यात् तद् आज्ञया च परिपालिता स्यात् अत्रापि वचनं शास्त्रफलं प्रवक्तरेति न्यायेन तत्पापं तैव भविष्यति इति भावः नियत इति च वञ्चनात् धर्मेषु अपि द्यूतादिषु मम वास इति ज्ञापितम् तत्तथैव कृत्वा नित्यः तत्तथेति अस्य अवश्यं स्थानं देयम् अयं च अधर्मबन्धु द्यूतादिश्च अधर्मः अतः स्थानान्तरे दत्ते तदपि अधर्मस्थानं भविष्यति इति विचार्य द्यूतादिकमेव स्थानं दत्तवान् इति द्यूतमिति। द्यूत अक्षकीरा अनाधान विषयं पानं